परमात्मने नमः अथ चतुर्दशोऽध्यायः श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्धय सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदं पिता त्वं रजस्तम इति गुणा प्रकृति सम्भवाः निबध्नन्ति महाबाहो देहे देहि नमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्घेन बध्नाति ज्ञानसङ्घेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्घेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजकर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत यस्तमश्चाभिभूय स त्वं भवति भारत रजसत्त्वं तमश्चैव तमस्सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विविद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणां शमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमसेतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहवृत तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमस भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः अन्यं गुणेभ्य करतारं यदा द्रष्टाणु पश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति
गुणानेतान्नतीत्यत्रिन् देही देहसमुद्भवान् जन्म मृत्यु जरा दुःखैः विमुक्तो मृतमश्नुते। अर्जुन उवाच कैर्लिङ्गैस्त्रिं गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैताम् त्रिगुणानतिवर्त्यते। श्री भगवानुवाच प्रकाशाञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि संप्रवृत्तानि न निवृत्तानि कांक्षति। उदासीनवदासीनः गुणेर्यो न विचाल्यते गुणावृतान्त इत्येव योऽवतिष्ठति निङ्गते। समदुःख सुख स्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः। मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतस्य उच्यते। माञ्चयो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते। ब्रह्मण हि प्रतिष्ठाम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादः।